यथाश्वमेघः क्रतुराट् देवानां च यथा हरिः। स्तवानामपि सर्वेषां तथा सप्तशतीस्तवः। यज्ञ सबमे जेना अश्वमेघ यज्ञके सर्वश्रेष्ठ मानल जाइत अछि। देवतामे जेना भगवान विष्णुके सर्वश्रेष्ठ देव मानल जाइत अछि, तहिना विभिन्न शास्त्र पुराणमे उपलब्ध स्तुति सबमे दुर्गा सप्तशतीके सर्वश्रेष्ठ स्तुति मानल जाइत अछि। शृणु देवि प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेहेनाप्यम्बा स्तुतिः प्रकाश्यते। ॐ अस्य श्रीदुर्गासप्तशती श्लोकमन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्रीमहाकाली महालक्ष्मी महासरस्वत्यै देवताः श्रीदुर्गाप्रीत्यर्थं सप्तश्लोकी दुर्गापाठे विनियोगः। ॐ ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसभीतिमसेकजन्तोः स्वस्तये स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणी नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमस्तुते। रोगान् शेखान् अपहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यस्मद्वैरिविनाशनम्। ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे ॐ ग्लौं क्लीं ॐ ग्लौं हुं क्लीं जुं सः ज्वाल ज्वाल ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विचे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते मन्त्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटवारिण्यै नमस्ते महिषार्दिनी नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनी जागृतं हि महादेवी जपं सिद्धिं कुरुष्व मे। ऐंकारी सृष्टरूपायै ह्रींकारी प्रतिपालका क्लींकारी कामरूपिण्यै बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चावयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धुं धुर्जटेः पत्नीं वां वीं वुं वागीश्वरी क्रां क्रीं क्रूं कालिका देवी सां सिं सुं मे शुभं कुरु। हुं हुं हुंकाररूपिण्यै जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमः।